हाथ जोड़ीने नमस्कार करवाना। नमो नमस्ते स्फटिक प्रभाय शशवेतहाराय सुमंगलाय सुपाशहस्ताय शशासनाय जलाधिनाथाय नमो नमस्ते। ओम भूर्भुवस्वः पुण्यवाचन देवताभ्यो नमः। आगर पाछळ बेफाई फुलावा दो। पुष्पम समर्पयामि। खींचा मना तो खींचो खराब था है भगवान टॉस થઈ ગયા ત્યાંથી આ બાજુ આવવા દેજો આ બાજુ ભગવાન ને આવવા દો પછી આમાં થારી ઈ કલશના જે ભગવાન છે અહીંયા વાતો પછી કરી લેજો આજે આપણે પાંચ પછી ફ્રી છીએ ડેલી આવવાનું વાતો કરવાની અહીંયા ભગવાન કલશ પાસે 5 પ્રકારના આશીર્વાદ લેવાના ભગવાન ઝૂલેલાલ दरियालाल ने प्रार्थना करवानी कि पहलो अमारो पुण्यनो उदय थाय, बीजो अमारो कल्याण थाय, तीजो आशीर्वाद दिवसे दिवसे हमारी प्रगति थाय, चौथो आशीर्वाद कि अमारो अमारा परिवारना जे सभ्य छे बधानो शरीर सारू रहे, शरीर सुख मळे अने पांचमो आशीर्वाद अपना घरे मां अन्नपूर्णा अने मां लक्ष्मीनो सदैव भंडार रहे। ये भगवान कलश पासे आशीर्वाद लेवाना। ब्राह्म्यं पुण्यर्मः षष्ठपादकारकं वेद वृक्षो भवन्नित्यं तत् पुण्याहं ब्रुवन्तु नः। બધા જ યજમાનોને બોલવાનો ભો બ્રાહ્મણા જેના આશીર્વાદ જોતા હોય એ બોલજો, ન જોતા હોય તો વાતો કરજો। મહ્યમ સહ કુટુંબિને महाजन नमस पूर्वाणाय आशीर्वचन अपेक्ष माणाय मया अद्य कृतस्य कर्मणः पुण्याहं कल्याणं वृद्धिं स्वस्ति श्रीः इति भवन्तः ब्रुवन्तु। भगवान पासे 5 प्रकारना आशीर्वाद मांग्या तमे ब्राह्मणों भगवान प्रतिनिधि स्वरूपे तमने आशीर्वाद आपे। ओम अस्तु पुण्याहं अस्तु कल्याणं कर्मरुद्यताम् आयुष्मते स्वस्ति अस्तु श्रीः अस्तु श्रीः अस्तु श्रीः। ओम मनसः काममाभूतिं वाचः पशुमहीमशूनारूपमन्यसरसोजः श्रीः श्रेयतामयि स्वाहा। हस्ती जलमादाय अनिल भाई चम्मच जल भरी राखजो। अनेन पंचवाक्ये पुण्यावाचन कृतस्य कर्मणा धाता विधाता प्रजापति प्रियतां नमः। ई पुष्प पत्रावी देवानो सतीश भाई त्या